वाचो वेगं मनसः क्रोधवेगं जिह्वा वेगम् उदरोपश्च वेगम् एतान् वेगान् यो विषहेत धीरः सर्वामपि मां पृथिवीं सशिष्यात् अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसङ्गश्च लौल्यञ्च षड्भिर्भक्तिर्विनश्यति उत्साहान्निश्चयात् धैर्यात् तत्तत्कर्म प्रवर्तनात् सङ्गत्यागात् सतो वृत्तेः षड्भिर्भक्तिः प्रसिद्ध्यति ददाति प्रतिगृह्णाति गुह्यमाख्याति पृच्छति भुङ्क्ते भोजयते चैव षड्विधं प्रीतिलक्षणम् कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशं शुश्रूषया भजनविज्ञमनन्यमन्य निन्दादिशून्यहृदमीप्सितसङ्गलब्ध्या दृष्टेः स्वभावजनितेर्वपुषश्च दोषैर्न प्राकृतत्वम् इह भक्तजनस्य पश्येत् गौङ्गाम्भसा न खलु बुद्बुदाफेन पङ्केर्ब्रह्मद्रवत्वम् अपगच्छति नीरधर्मे स्यात् कृष्णनामचरितादिसितापि यद्या पित्तोपतप्तरसनस्य नारोचिकानु किन्त्वादरादनुदिनं खलु सैव जुष्टा स्वाद्विक्रमाद्भवति तद्गदामूलहन्त्री तन्नामरूपचरितादिषु कीर्तनानुस्मृत्योः क्रमेण रसना मनसि नियोज्य तिष्ठन् व्रजेतदनुरागे जनानुगामी कालन्नयदखिलम् इति उपदेशसारम् वैकुण्ठाज्जनितो वरामधुपुरी तत्रापि रासोत्सवात् वृन्दारण्यमुदारपानिरमनात् तत्रापि गोवर्धनः राधाकुन्दमिहापि गोकुलपतेः प्रेमामृताप्लावनात् कुर्यादस्य विराजतो गिरितकी सेवां विवेकिनकः कर्मिभ्यः परितो हरेः प्रियतया व्यक्तिं ययुर्जानिनस् तेभ्यो ज्ञानविमुक्तभक्तिपरमाः प्रेमैकनिष्ठास्ततः तेभ्यस्ताः पशुपालपङ्कजदिशस्ताभ्योऽपि साराधिका पृष्ठा त्वद्वदीयन्तदीयसरसीताम्ना